नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं लघुकथाकाव्यस्य चतुर्दश कथायाः विषये आलोचनां करिष्यामः। एतस्याः चतुर्दशकथायाः शीर्षकस्य नाम भवति भाषणेन जनस्य परिचयः। तर्हि आगच्छन्तु तदारम्भं कुर्मः। कस्माच्चित् ग्रामात् बहिर् एकः नेत्रहीनः साधुः अवसत्। स अत्यन्तं बुद्धिमान् आसीत्। प्रतिदिनं लोकेभ्यः नित्योपदेशम् अददात्। एकदा आखेटार्थं तस्य राज्यस्य राजामात्यसेवकाः तेनैव मार्गेण अगच्छन्। मार्गे गमनवेलायां राजा नेत्रहीनं साधुम् अपृच्छत्, भोः महात्मन्, किमनेन मार्गेण केऽपि गतवन्तः? साधुः उक्तवान्, राजन्, मृगाः धावं धावं गतवन्तः इत्यहम् अनुमिनोमि। एतत् श्रुत्वा राजा अग्रे अचलत्। तदनु अमात्यः आगत्य साधुम् अपृच्छत्, भोः साधो, केऽपि अनेन अध्वना गतवन्तः किमु? साधुः उत्तरयत्, अनेन मार्गेण राजा अगच्छत्। भवानपि अनेन मार्गेण गच्छतु इति। मन्त्रिणः गमनात् परं सेवकः आगत्य पृष्टवान्, भोः अन्धा, अनेन मार्गेण केऽपि गतवन्तः वा? साधुः अवदत्, राजा मन्त्रिणौ अनेन मार्गेण गतवन्तौ, अतः त्वम् अपि अनेन मार्गेण गच्छ इति। त्वम् अन्धोऽपि कथं राजानमागतमिति ज्ञातवान्? सेवकं ज्ञातवान् इति तस्य शिष्यः पृष्टवान्। तदनु तं महात्मा साधुः अवोचत्, प्रथमजनाः मत्सदृशं साधारणजनं महात्मा इति सम्बोधयत्। तदाहम् अजानं स जनः निश्चयेन उच्चकोटिशिक्षितश्च भवेत्। द्वितीयजनः आगत्य मां साधो इति सम्बोधयत्। तस्मात् अहं तं मध्यमजनः इति अज्ञाशिषम्। तृतीयजनः आगत्य मां अन्धः इति सम्बोधयत्। तस्मात् अहं ज्ञातवान्
अवश्यमेव अयम् अधमजनः नीचजनः स्यात् इति। एतेभ्यः सर्वेभ्यः अहं राजा मंत्री सेवकानां तुलनाम् अनुमानेन अकरवम्। राजन् जनस्य कथनात् एव तस्य परिचयः मया लब्धः इति। शिक्षा मानवः सर्वदा मिष्टभाषी भवेत्। अयमेव एकः उत्तमगुणः तन्मानवस्य भवति। अनेन संसारे नानाकार्याणि संसाध्यन्ते। सुचारुरूपेण कार्याणि कर्तुं शक्यन्ते। कथनशैली एव साधारणजनान् उत्तमजनरूपेण परिचाययति। अस्मादुच्यते विचिन्त्य कथयन्तु जनं, मिष्टभाषणे तोषयन्तु मनः। अद्य एतावत् पर्यन्तं 14 कथायाः विषये वयम् आलोचनां कृतवन्तः। श्वः 15 कथायाः विषये आलोचनां करिष्यामः। धन्यवादाः। नमो नमः।